अद्य अस्माकं सूत्रम् अस्ति हे म परे वा। किं सूत्रम् अस्ति? हे म परे वा। एतद् अपि सूत्रं मकारादेशम् एव विदधाति। अस्तु, किन्तु विकल्पेन मकारादेशः अत्र भवति। मकारस्य मकारादेशः विकल्पेन क्रियते हे म परे वा इति सूत्रेण। मूराजी समको इत्यत्र अस्माभिः दृष्टं यत् क्विबन्त राजधातौ परे। अत्र मया उक्तम् आसीत् राजतौ इति कुतः आगतं इति अहं श्वः वदिष्यामि। अत्र किम् अस्ति, राज इति एक प्रत्ययान्तः धातुनिर्देशाय प्रत्ययद्वयं भवति खलु, इकश्तिपौ धातुनिर्देशे। तर्हि इक प्रत्ययान्तः राजशब्दः अत्र वर्तते। राजधातोः इक प्रत्यये कृते सति राज इति रूपम् अस्ति। तस्यैव सप्तम्येकवचने रूपम् अस्ति राजतौ इति। सम्यक् खलु? राजतौ इति यः राजि इति एक प्रत्ययान्तेन निर्देशः, पुनः राजतौ इति यद् अस्ति स्तिप् प्रत्ययस्य सप्तम्येकवचनान्तं रूपम् अस्ति, अतः राजतौ इति जातम्। यतोहि अत्र तकारः अपि दृश्यते। तर्हि प्रत्ययद्वयमपि धातुनिर्देशाय एव क्रियते, अतः अत्र राज्रिदीप्तौ धातुः गृह्यते। अस्तु, तर्हि अग्रे चलामः। हे म परे वा इति सूत्रम् अस्ति। अत्र पदत्रयं दृश्यते, हे पुनः म परे पुनः वा। सम्यक् खलु? अत्र मूनुस्वारः इत्यतः मह इति पदम् आगच्छति षष्ठ्येकवचनान्तं। पुनः मूराजी समः को इत्यतः अपि मह इति आगच्छति। मूराजी समः को इत्यत्र मह राजी समः को विसर्गस्य ओकारः जातः आसीत्, किन्तु अत्र मह यः अस्ति सः प्रथमा एकवचनान्तम् अस्ति। अत्र मया उक्तम् आसीत् यत् मूराजी समः क्वौ इत्यत्र यः मह इति पदम् अस्ति, मू इति पदम् अस्ति, तत्र अकारः मकारे अकारः उच्चारणार्थः अस्ति तत्र इति मया उक्तम् आसीत् ह्यः। अतः उच्चारणार्थ अकारेण सह मह इति रूपं निष्पादितम् अस्ति प्रथमा एकवचने। एतत् स्पष्टम् अस्ति खलु? पुनः अयं मह कुतः आगतः? मूनुस्वारः इत्यतः। एवं प्रकारेण हे म परे वा मह पुनः मह, एवं प्रकारेण पञ्चपदानि अत्र सन्ति। सम्यक् खलु? हे इति हकारस्य सप्तम्येकवचनान्तं रूपम्। अस्तु, एवम् अत्रापि पश्यन्तु, अत्रापि हकारे अकारः उच्चारणार्थः, एवं कृत्वा हे इति रूपं निष्पादितम्। अस्तु, पुनः म परे इत्यपि सप्तम्यन्तं रूपम् अस्ति। वा इति विकल्पबोधकं पदम्, अतः विकल्पेन इदानीं यत्किमपि कार्यं भविष्यति तत् विकल्पेन भविष्यति इति तु सुस्पष्टम् अस्ति। अस्तु, अतः अस्य अर्थविचारं कुर्मः। हे म परे वा, अत्र हे अस्ति पुनः म परे उभयमपि सप्तम्यन्तं पदम् अस्ति, अतः द्वयोः सम्बन्धः भविष्यति। अतः म परे हे इत्येवम् अन्वयः भवति। म परे हे, अत्र म परे इति यत् पदम् अस्ति तत् समस्तं पदम् अस्ति। मकारः परः यस्मात् स म परः तस्मिन् इत्युक्ते अत्र बहुव्रीहि समासः अस्ति। अतः मकारः परे यस्मात्, इदानीम् अन्यपदार्थः अत्र हकारः भवति, अतः मकारः परे यस्मात् हकारात् तस्मिन् परे इत्येवं प्रकारेण म परे हे इत्यस्य सम्पूर्णार्थः गृह्यते। अत्र सप्तमी अस्ति अतः परे इति अर्थः लेखितुं शक्यः खलु? परे, एतस्मिन् परे सामान्येन। पुनः म परे इत्युक्तं चेत् मकारः परः यस्मात् यस्मात्
स भवति म परः अस्तु स म परः तस्मिन् पुनः तस्मिन् इति सप्तम्यन्तं रूपम् अस्ति अत्र म परे इति अतः तस्मिन् पुनः तस्मिन् इति अन्यपदार्थः अस्ति खलु तस्मिन् पुनः हे इत्यस्य सम्बन्धः भवति अतः हकारे परे इत्येवं प्रकारेण अस्य सम्पूर्णार्थः आयाति म परे हे इत्यस्य अतः किं स्वीक्रियते अत्र म परे इति सामान्येन स्वीक्रियते इत्युक्ते अत्र हकारः भवतु पुनः मकारः भवतु इत्युक्ते तादृशः हकारः परे इष्यते यस्मात् परे मकारः अपि भवेत् इति म परे हे इत्यस्य अर्थः भवति अयम् अर्थः स्पष्टः खलु म परे हे इत्यस्य अस्तु पुनः म परे हे मकारस्य म इत्यस्य मकारस्य लेखितुं शक्यः खलु मकारस्य मकारस्य अस्ति चेत् स्थाने इति आयास्यति मकारस्य मकारस्य पुनः स्थाने इति आयाति कुतः आयाति वदन्तु षष्ठ्यस्थाने तर्हि स्थाने इति आयाति मकारस्य स्थाने पुनः मह इति प्रथमा एकवचनान्तम् अस्ति अतः आदेशः भविष्यति खलु अतः मकारः आदेशः आदेशः पुनः वा इति अस्ति अतः विकल्पेन मकारः आदेशः इदानीं पश्यामः अस्य कः अर्थः निष्पन्नः मकारः परः यस्मात् स म परः तादृशे हकारे परे तस्मिन् हकारे परे इत्युक्ते तादृशे हकारे परे इत्यपि वक्तुं शक्नुमः तादृशे हकारे परे मकारस्य स्थाने मकारः आदेशः विकल्पेन भवति इति अस्य सूत्रस्य अर्थः आयाति अस्तु अस्य एतावता स्पष्टं खलु अयम् अर्थः स्पष्टः इदानीं परिस्थितिं पश्यामः अस्य अत्र मकारः भवेत् पुनः अत्र हकारः अपेक्षितः यतोहि हे इति उक्तं पुनः म परे हे इति उक्तम् अतः अत्र हकारः तु भवेदेव ततः परे मकारः अपि भवेत् यदि केवलं हकारः अस्ति चेत् अयम् आदेशः न भविष्यति म इति अपेक्षितम् एनं कथं लेखितुं शक्नुमः वयं म इति योजयित्वा अस्तु तर्हि अस्य मकारस्य स्थाने विकल्पेन मकारादेशः भवति अस्तु एकस्मिन् पक्षे मकारादेशः भवति मकारस्य मकारादेशः पुनः एकस्मिन् पक्षे न भवति अत्रापि तादृशः एव विषयः यथा यः पृष्टः आसीत् खलु हिमांशुजी पृष्टवन्तः आसन् यत् मूराजी समः को इत्यत्र समः मस्य मकारादेशः किमर्थम् तर्हि अत्रापि मकारस्य मकारादेशः कृतः एकस्मिन् पक्षे मकारघटितं रूपम् अपि भवतु एतदर्थम् अयम् आदेशः कृतः वर्तते पुनः यस्मिन् पक्षे मकारादेशः न भवति चेत् किं शास्त्रं प्रवर्तिष्यते सामान्येन यत् उत्सर्गशास्त्रम् अस्ति अस्माकं तर्हि मकारानन्तरं हकारः अस्ति चेत् सामान्येन किं शास्त्रं प्रवर्तते मोनुस्वारः तर्हि यस्मिन् पक्षे मकारादेशः न भविष्यति चेत् मोनुस्वारः इत्यनेन अनुस्वारादेशः अस्तु इदानीम् अस्य उदाहरणं पश्यामः पश्यन्तु पूर्वं एतस्य अर्थं पश्यामः किञ्चित् ग्रन्थे किं लिखितम् अस्ति अत्र लिखन्ति हे म परे वा इति सूत्रं लिखितम् पुनः लिखन्ति म परे हकारे परे तर्हि म परे इत्यस्य अस्माभिः अर्थः एवम् अवगन्तव्यः पुनः हकारे परे मस्य मो वा इत्युक्ते मकारस्य मो वा
अत्रापि मस्य इति अकारोच्चारण युक्त मकारस्य रूपम् अस्ति। अस्तु, नो चेत् किं भवति यदि हलन्त म इत्यस्य षष्ठ्यन्तं रूपं कुर्मः चेत् किं भवेत्? अच इत्यस्य किं भवति षष्ठ्यन्तं, वदन्तु। अचः, तर्हि म इत्यस्य किं भविष्यति षष्ठ्यन्तं रूपम्? मह। यद्यपि म आदेशः करणीयः, किन्तु मह इति न लिखन्ति, अपि तु मस्य लिखन्ति। तर्हि मस्य इत्यनेन एतद् आयाति यत् म इति पूर्णः आदेशः भवेत्, यतोहि म इत्यस्यैव षष्ठ्यन्तं रूपं मस्य भवति। किन्तु अत्र उच्यते, अत्र अकारः उच्चारणार्थः एव केवलम्, आदेशः तु अयमेव भविष्यति। अस्तु, एतद् अवगन्तव्यम्। पुनः मस्य मो वा विकल्पेन मकारस्य मकारादेशः क्रियते। इदानीम् उदाहरणं पश्यामः। किम् अस्ति, पुनः किं शब्दः अस्ति, किम् अस्ति, पुनः मलयति अस्ति। अत्र हकारः परे अस्ति खलु, तदनन्तरं किं वर्तते वदन्तु? मकारः मलयति, अतः म हकारः अस्ति, पुनः मकारः अस्ति, पुनः अकारः अस्ति, पुनः लयति इति। अस्तु, पुनः अत्र मकारः अपि वर्तते, तर्हि अनेन सूत्रेण किम् उच्यते? म परे हकारे परे, तर्हि अत्र म परे हकारः अस्ति खलु, म परे हकारः अस्ति इत्युक्ते तादृशः हकारः यद् यस्मात् परे मकारः भवेत्, तर्हि तादृशः हकारः अस्ति अत्र। तादृशे हकारे परे इत्युक्ते म परे मकारस्य स्थाने मकारादेशः विकल्पेन भवति, सम्यक् खलु, मकारादेशः विकल्पेन भवति। तर्हि एतत् केन सूत्रेण उच्यते, मकारस्य स्थाने मकारादेशः विकल्पेन? हेमपरे वा इति सूत्रेण उच्यते। अतः किम् इत्येतदनन्तरं यदा मलयति इति क्रियापदं भविष्यति चेत् मकारस्य स्थाने विकल्पेन मकारादेशः अपि भविष्यति, तत् अशुद्धं न वक्तव्यम्। अस्तु, तर्हि किं मलयति इति रूपं भविष्यति एकस्मिन् पक्षे, इत्युक्ते एवमेव स्थास्यति, किं मलयति, मलयति। अस्तु, अपरस्मिन् पक्षे यदा मकारादेशः न भविष्यति चेत् कस्य शास्त्रस्य प्रवृत्तिः अत्र? मोनुस्वारः इत्यस्य। अतः मकारस्य स्थाने अनुस्वारादेशः भविष्यति, तर्हि अनुस्वारः भवति चेत् किम् इति रूपं निष्पद्यते, तर्हि किं मलयति, किं मलयति। अस्तु, एवं प्रकारेण अस्य रूपद्वयं निष्पद्यते। मलयति इति मलचलने धातुः अस्ति, मलचलने। अस्तु, अयं धातुः अस्ति चलने अर्थे, चलने पादविक्षेपः चलनम्। अस्तु, वयं चलामः खलु, तस्मिन् एव अर्थे मलयति इति धातुः अस्ति। अस्तु, तर्हि किं मलयति इत्यत्र मकारस्य मकारादेशः विकल्पेन भवति चेत् एकस्मिन् पक्षे किं मलयति, पुनः एकस्मिन् पक्षे किं मलयति इति रूपद्वयं निष्पद्यते। एतद् एव अस्माकं ग्रन्थे उदाहरणं दत्तमस्ति, किं मलयति, किं मलयति इति। एवं प्रकारेण अत्र रूपद्वयं निष्पद्यते। एतत् स्पष्टं खलु इदानीम्? अस्य सूत्रार्थः स्पष्टः, हेमपरे वा इत्यस्य वारं पुनः ज्ञापयन्तु कृपया, अहं विलम्बेन आगतः। कश्चन ज्ञापयितुम् इच्छति अत्र, एतद् वदन्तु, हे इत्यत्र का विभक्तिः अस्ति अत्र?
अर्चना जी भवती क्या पेष्यति? आम महोदया आम वदन्तु कृपया। हे इत्यत्र सप्तमी विभक्ति एकवचनम् अस्ति तर्हि किं भविष्यति? परे के परे हकारस्य परे हे हकारस्य सप्तमी विभक्ति अस्ति अतः हकारस्य परे म परे मकारस्य सप्तमी विभक्ति अस्ति तो मकारे मकारस्य परे वा विकल्पेन म परे इति पदे सप्तमी विभक्ति अस्ति अतः म परे इति तु सप्तम्यन्तम् अस्ति एव अतः उभयमपि सप्तम्यन्तम् इदानीं वदन्तु किं भवति इदानीं मकारे परे हकारे परे च अत्र मो अनुस्वारः इति अनुवृत्ति आगतम् तर्हि मह मह अत्र आगमिष्यति षष्ठी भक्ति एकवचने स्थाने के तर्हि के स्थान पर भविष्यति तो मकारे परे हकारे परे च मकार मकारस्य स्थाने पश्यन्तु अर्चना जी मकारे परे हकारे परे च न वक्तव्यं तत् त्रुटिः भविष्यति तत् मकार परक हकारे परे एकमेव अपेक्षितम् अस्तु हकार हकार परे एव अपेक्षितम् किन्तु तादृशः हकारः अपेक्षितः यस्मात् परे मकारः एतद् अवगच्छन्तु म परे रहने वाला ऐसा हकार चाहिए हमको जिसके बाद में म हो ये है म परक हकार म परे हकारे परे इत्युक्ते म परक हकार म परे यस्मात् तादृशे हकारे परे अस्तु इदानीं वदन्तु अस्तु महोदय म परक हकार म परक हकार म परक हकार हकारे परे हकारे परे म स्थाने यदि मकार मकार न म स्थाने मकार देशः भवति मकारस्य स्थाने अस्तु अतः विकल्पेन भवति तर्हि किं मलयति इत्यत्र वदन्तु किं भवति किं मलयति एकं तु विकल्पेन भविष्यति एकं तर्हि यदि यदि विकल्पेन भविष्यति चेत् अत्र मो अनुस्वारः योजयिष्यामि उपरि अनुस्वारः दास्यामि किं मलयति भविष्यति यदि एवमेव लिखामि चेत् किं मलयति इति भविष्यति यदि मकारादेशः जातः चेत् किं मलयति इति मकारादेशानन्तरम् एव अत्र आदेशः कृतः एव अस्तु किं मलयति पुनः मोनुस्वारः यदा विकल्पः भवति मकारस्य मकारादेशः विकल्पेन अस्ति विकल्पपक्षे अत्र अनुस्वारादेशः भवति मोनुस्वारः इत्यनेन हिमांशु जी स्पष्टम् इदानीं स्पष्टं परञ्च एका शङ्का अस्ति कि मूरादिसमाकौ इत्यनेन सूत्रस्य मकारस्य स्थाने मकार आदेशं यदा भविष्यति चेत् अत्र मोराजी समको इत्यस्य विषयः नास्ति तत्र पश्यन्तु एतत् सावधानतया एकवारं महोदय पुनः मकारस्य स्थाने तदेव अत्र अत्र एकस्मिन् पक्षे मकार घटितम् अपि रूपं भवतु एतदर्थं मकारादेशः कृतः अत्र मोनुस्वारः इत्यस्यापि प्रवृत्तिः भवति किन्तु किं मलयति इति शास्त्र इति स्वरूपम् अपि भवतु एतत् किमपि शास्त्रं न विदधाति अतः अशुद्धं स्वीकरिष्यते एवं लिखामः चेत् किन्तु यदि अस्माकं पार्श्वे हे म परे वा इति सूत्रं मकारादेषु विधायकम् अस्ति इत्युक्ते मकार विधायकं शास्त्रम् अस्ति चेत् शास्त्रबलेन एतत् शुद्धं भवति एवं सामान्येन लिखामश्चेत् शुद्धं न भवति अस्तु मोनुस्वारः इति नित्यविधिः अस्ति अतः तस्य वैकल्पिकत्वविधानाय एतत् सूत्रम् अतः एतद् उच्यते हेम परे वा इति शास्त्रं मोनुस्वारः इत्यस्य विकल्पापवादः एवमपि क्वचित् क्वचित् उक्तं वर्तते इत्युक्ते तस्य विकल्पेन अपवादः अस्ति एकस्मिन् पक्षे अपवादः अस्ति एकस्मिन् पक्षे यदा अस्य प्रवृत्तिः नास्ति तदानीं तस्य अपवादः नास्ति स्पष्टं खलु अस्तु अग्रे चलामः तर्हि एतदेव उदाहरणम् अस्माकं दत्तम् अस्ति अत्र हेम परे वा इत्यस्य किं मलयति किं मलयति किं मलयति अत्र अनुस्वारघटितमपि रूपं साधु मकारघटितमपि रूपं साधु यतोहि मकारादेशविधायकं शास्त्रम् अस्ति अत्र किं शास्त्रम् अस्ति वदन्तु एकवारम्
किम शास्त्रम अस्ति मकारादेश विधायकम मूलस्वर मूलस्वर मकारादेश अनुस्वारादेश विधायक नहीं हे मां परिवार परेवा किंतु विकल्पेन विदधाति अतः एकस्मिन् पक्षे मोनुस्वारः इत्यनेन अनुस्वारः अपि अस्तु एतद् एवम् अपि लेखितुं शक्नुवन्ति हेम परेवा इत्यनेन मकारस्य स्थाने मकारादेशः यस्मिन् पक्षे आदेशः नास्ति चेत् मोनुस्वारः इत्यनेन अस्तु एवं स्पष्ट प्रतिपत्तिः भवति मोनुस्वार इत्यनेन अस्य अनुस्वारादेशः सम्यक् खलु इदानीं स्पष्टम् अग्रे चलामः हरि ओम् आम् वदन्तु हरि ओम् आम् महोदय मोनुस्वार नित्य अस्ति नित्यविधि अस्ति अपि हेम अपरेव विकल्पविधि अस्ति आम् विकल्पविधि अस्ति आमां धन्यवादः यतो हि वा इति अस्ति खलु मोनुस्वार इत्यत्र वा इति पदं नास्ति अतः नित्यमेव अयम् अनुस्वारं विदधाति अस्तु तर्हि अग्रे चलामः एतत् स्पष्टम् एतस्य अन्यान्यपि उदाहरणानि वयं द्रष्टुं शक्नुमः म परक हकारः अपेक्षितः केवलम् अत्र अयं सावधानतया ज्ञेयः मोराजी समः को इत्यत्र किम् आसीत् क्विबन्त राजधातुः अपेक्षितः आसीत् पुनः सम इत्यस्य मकारस्य मकारादेशः क्रियते स्म किन्तु अत्र किम् अपेक्षितम् अत्र मकारः कस्य अस्ति कस्य नास्ति इति नोक्तं सामान्येन मकारः भवतु तदनन्तरं म परक हकारः अस्ति इत्युक्ते म परे हकारः अस्ति तस्मिन् परे तर्हि मकारस्य स्थाने विकल्पेन मकारादेशः भवति यस्मिन् पक्षे च मकारादेशः न भविष्यति तस्मिन् पक्षे मोनुस्वारः इत्यनेन अनुस्वारादेशः सम्यक् खलु अग्रे चलामः इदानीम् इदानीम् अस्माकम् अत्र एकं वार्तिकम् आगतम् अस्ति हेम परे वा इति सूत्रे एकं वार्तिकम् उच्चरितं विद्यते यवल परे यवला वा यवल परे यवला वा एतत् वार्तिकम् अत्र सूत्रे वर्तते अस्तु अनेन किञ्चित् अतिरिक्तविधानं क्रियते अत्र पश्यन्तु वार्तिके यवल परे इति एकं पदमस्ति यवल परे पुनः यवलाः यवलाः इति बहुवचनान्तं रूपम् अस्ति पुनः वा इति पदम् अस्ति विकल्पबोधकम् अतः अनेनापि वार्तिकेन विकल्पेनैव कार्यं क्रियते इति तु स्पष्टम् अस्ति किन्तु किं कार्यं क्रियते इति अस्माभिः इदानीं दृश्यते अत्रापि अत्र पश्यन्तु हे म परे वा इति सूत्रे वार्तिकम् इदम् आगतम् अस्ति अतः तस्य यः विषयः तस्मिन् परे तस्य यः विषयः स एव विषयः अस्यापि भवति अतः अत्रापि हे इति पदं सम्बध्यते पुनः मह इति पदं सम्बध्यते हे इति पदं हे इति पदं सम्बध्यते हे मपरे वा इति सूत्रात् पुनः मह इति पदं सम्बध्यते मोनुस्वारः इत्यतः अतः षष्ठीकवचनान्तम् अस्तु मोनुस्वारः इत्यतः मह इति पदं सम्बध्यते अतः षष्ठीकवचनान्तं भवति इदानीं यवलपरे इति समस्तं पदं भवति एतदपि समस्तं पदं भवति यवलाः इति अत्र किं किं वर्तते इति पश्यामः यवलपरे इति सामान्येन सप्तम्यन्तं रूपम् अत्र यवलपरे इत्यस्य यश्च वश्च लश्च इति यवलाः अत्र उच्चारणार्थक अकारेण सह उच्यते चेत् यश्च वश्च लश्च एवं यवल इति अवगन्तव्यम् यः च वः च लः च अस्तु एवम् अस्ति यः च वः च लः च इति
यवलाः। अत्र सर्वत्र उच्चारणार्थकः अकारः अतः य पुनः व पुनः ल इति अवगन्तव्यम् अत्र। अस्तु, यः च वः च लः च इति यवलाः, पुनः तस्मिन् यवलाः पराः यस्मात्, यवलाः अस्ति खलु, पुनः यवलाः पराः यस्मात्। असौ यवलपराः। अस्तु, तस्मिन् एतदपि सप्तम्यन्तं रूपम् अस्ति, अतः तस्मिन् यवलपरे, यवलपरः अपि कर्तुं शक्यते। यदि एकवचने वयम् इच्छामः चेत् यवलपरः, यदि बहुवचने इच्छामः चेत् यवलपराः इति लेखितुं शक्यते। किन्तु यदि बहुवचने करिष्यते चेत् तस्मिन् तयोः तेषाम् एवं प्रकारेण बहुवचने रूपं भविष्यति। किन्तु एक सप्तम् एकवचनान्तं रूपम् अस्ति, अतः एकवचने एव अस्माकम् अत्र प्रयोगः करणीयः। यः च वः च लः च इति यवलाः, यवलाः पराः यस्मात्, स यवलपरः तस्मिन् यवलपरे इत्येवं, यथा म परे इति अस्माभिः दृष्टं खलु, तथैव यवलपरे इति रूपम् अपि अत्र वर्तते। पुनः हे इति पदम् अपि सप्तम्यन्तं वर्तते, अतः यवलपरे हे, यवलपरे हे अथवा हे यवलपरे इत्येवं किमपि लिखामः चेत् हकारे परे, हकार हे इत्यस्य कः अर्थः भवति, हकारे परे। सम्यक् खलु, अवबुध्यते एतत्? आम्, मध्ये मध्ये किञ्चित् आम् इत्यादिकं वदन्ति चेत् मम सौविध्यम्। हे इत्यस्य इत्युक्ते हे इत्यस्य हकारे परे इत्यर्थः, हकारे परे। सम्यक् खलु, तर्हि यवलपरे हकारे परे इत्येवं प्रकारेण अन्वयः भवति। पुनः यवलपरे इत्यस्य वयम् अर्थं दृष्टवन्तः, यकारश्च वकारश्च लकारश्च पराः यस्मात् इत्युक्ते एते वर्णत्रयः, वर्णत्रयं यस्मात् हकारात् परे अस्ति सः किम् उच्यते, यवलपरक हकारः उच्यते। अतः हे यवलपरे इत्यनेन किं स्वीकरणीयं, हकारः स्वीकरणीयः, पुनः तदनन्तरं यकारः भवेत् कदाचित्, कदाचित् अयं हकारः भवेत्, पुनः कदाचित् एवं हकारः भवेत्। अस्तु, एतत् उच्यते यवलपरे हे इत्युक्ते हकारे परे। कस्मात् परे भवेत् एतत् इति जिज्ञासायाम् अत्र मह इति आयाति, मकारस्य स्थाने आदेशः करणीयः। अस्तु, म पर यवलपरे हे परे मकारस्य स्थाने, मह इति षष्ठ्यन्तम् अस्ति अतः मकारस्य स्थाने पुनः यवलाः, यवलाः इति अत्र प्रथमान्तं पदमस्ति अतः यवलाः आदेशाः वा विकल्पेन भवन्ति इति अस्य अर्थः आयाति। एकवारं पदरीत्या पश्यामः चेत् यवलपरे हे परे मकारस्य स्थाने यवलाः आदेशाः विकल्पेन भवन्ति। सम्यक् खलु, अयम् अस्य अर्थः भवति। एतस्य परिस्थितिं पश्यामः, एतत् मार्जयामि वा, पदार्थः स्पष्टः खलु? आम् महोदय। अस्तु, एतस्य परिस्थितिं पश्यामः किं भवति, अत्र मकारस्य स्थाने आदेशः क्रियते, कस्य स्थाने आदेशः क्रियते, मकारस्य स्थाने, कदा आदेशः क्रियते, यवल परे हकारे परे। तर्हि अयं भवेत् अथवा अयं भवेत् पुनः अयं भवेत्। अस्तु,
एवं यदि भवति मकारानन्तरम् एतद् भवति मकारानन्तरम् एतद् भवति मकारानन्तरम् च एतद् भवति तर्हि मकारस्य स्थाने यव लाह आदेशाः भवन्ति इति उक्तं वर्तते। इदानीं पश्यन्तु अत्र निमित्तम् अपि त्रयम् अस्ति। अत्र निमित्तं पुनः आदेशः आदेशः अस्माकं कः यकारश्च वकारश्च लकारश्च इति यवलपरे इत्यत्र अस्माभिः एकः अंशः दृष्टः आसीत् खलु यवलाः स एव इत्युक्ते स एव विग्रहः यवलाः इत्यस्यापि भवति। य व ल इति गृह्यते यकारश्च वकारश्च लकारश्च यवलाः अत्र इतरेतर योगद्वन्द्वसमासः भवति अत्र च बहुव्रीहि समासः वर्तते यतोहि अन्यपदार्थः हकारः गृह्यते अत्र पुनः यवलाः इत्यत्र य व ल एतेषामेव ग्रहणं वर्तते अतः यवलाः इति बहुवचने अस्ति इति कृत्वा अत्र इतरेतर योगद्वन्द्वसमासः वर्तते अतः य व ल अस्माकं के सन्ति आदेशाः आदेशाः सन्ति खलु अतः आदेशः त्रयम् अस्ति स्थाने तु अस्माकम् एकमेव यस्य स्थाने आदेशः करणीयः स तु मकारः एव वर्तते किन्तु कदा करणीयः यकार परे हकारे परे वकार परे हकारे परे लकार परे हकारे परे अतः अत्र निमित्त आदेशयोः यथा संख्यं भवति सम्यक् खलु अतः यदा मकारानन्तरं यकारपरे हकारः अस्ति तर्हि मकारस्य स्थाने यकारादेशः सम्यक् यदा च मकारानन्तरं वकारपरे हकारः अस्ति चेत् मकारस्य स्थाने वकारादेशः पुनः लकारपरे हकारः अस्ति मकारानन्तरं चेत् मकारस्य स्थाने कः आदेशः मकारस्य स्थाने कः आदेशः भविष्यति वदन्तु इदानीं पश्यन्तु इदानीम् अत्र एकः विषयः इतोपि अस्ति मकारः इत्युक्ते मकारस्य उच्चारणस्थानं किं भवति नासिका भवति यम गणानां नासिका च तर्हि मकारस्य उच्चारणस्थानं नासिका अस्ति अतः इत्युक्ते अयम् अनुनासिकः अपि भवति खलु यतोहि उप उपध्वनीयानाम् ओष्ठौ इत्यनेन ओष्ठस्थानम् अस्ति पुनः अनु इत्युक्ते नासिकास्थानम् अपि अस्ति अतः मुखसहित नासिकयोच्चार्यमाणत्वात् अयम् अनुनासिकः भवति अतः अस्य स्थाने यः आदेशः स अनुनासिकः एव भवेत् इत्युक्ते मकारस्य स्थाने यदि वयं यकारादेशं कुर्मः तर्हि अनुनासिकधर्मयुक्तम् एव कुर्मः चेत् वरं यदि नास्ति चेत् विधानं नास्ति अनुनासिकत्वस्य तर्हि चिन्ता नास्ति किन्तु य व ल इत्येतेषां भेदद्वयम् अस्माभिः ज्ञायते खलु कः भेदः भवति अस्य अनुनासिका अननुनासिकत्वाभ्यां यवला द्विधा इति उक्तं वर्तते अतः य इत्यस्य अपरः भेदः भवति अनुनासिक ञ इति बकारस्य व इति पुनः लकारस्य ल इति सम्यक् अतः मकारस्य यः आदेशः भविष्यति मकारः अनुनासिकः अस्ति इति कृत्वा अनुनासिकः एव आदेशः अत्र भविष्यति यद्यपि अत्र यवला इति उक्तम् किन्तु यवला इत्यत्र इत्युक्ते धर्मसाम्यकारणात् गुणसाम्यकारणात् अत्र य व ल एव आदेशाः भवन्ति सम्यक् खलु एतद् अवगन्तव्यम् वदन्तु महोदय इतोपि मूलरूपेण य उच्चारण स्थानम् इचु यशानां तालु आम् यकारस्य उच्चारण स्थानं तालु अस्ति म उच्चारण स्थानम् अनुनासिका अस्ति अपि तु किञ्चित् नासिका अष्टौ च आम् तर्हि किं मतलब् उच्चारण स्थानं भिन्नम् अस्ति तर्हि केन प्रकारेण परम् अस्ति भवती उक्तवती कि वरम् एतम् अस्ति श्रेष्ठम् अस्ति तर्हि केन प्रकारेण उच्चारण अयमपि अनुनासिकः अस्ति खलु इति
अस्माभिः इदानीं पंक्ति उक्ता खलु यवलाः अनुनासिका अननुनासिकत्वाभ्यां यवला द्विधा तर्हि अनुनासिक अननुनासिक भेदेन यवल इत्येतेषां भेदद्वयं द्वयं भवति अतः मकारः अपि अनुनासिकः अस्ति खलु अयमपि अनुनासिकः अयमपि अनुनासिकः उभयत्र अनुनासिकत्वम् अस्ति खलु अतः अयम् अनुनासिकत्वधर्मम् आदाय अस्तु मकारस्य स्थाने य इति आदेशः कदा भवति य इति आदेशः यदा कीदृशः हकारः अपेक्षितः अत्र मकारानन्तरं मकारस्य परक हकारः अपेक्षितः मकारस्य स्थाने य आदेशः तदा भविष्यति यदा य परक हकारः परे भवति सम्यक् खलु तथैव मकारस्य स्थाने व आदेशः तदा भविष्यति यदा कीदृशः हकारः भवेत् ह परे वा परे वकार परक हकारः अस्ति चेत् पुनः मकारस्य स्थाने ल इति आदेशः कदा भविष्यति यदा ल परे हकारः हां ल परक हकारः अस्ति चेत् एवं प्रकारेण यवल परे यवला वा इति सूत्रेण विधानं क्रियते किन्तु अयम् आदेशः यः अस्ति पश्यन्तु अयम् आदेशः विकल्पेन भवति तर्हि एकस्मिन् पक्षे एते आदेशाः भवन्ति एकस्मिन् पक्षे च विकल्पपक्षे एते आदेशाः न भवन्ति सम्यक् यवल परे यवला वा इति वा इति पदं अत्र वार्तिके लिखितं चेत् अयम् आदेशः यवल आदेशाः विकल्पेन भवन्ति तर्हि अत्र उदाहरणं पश्यामः यदा अत्रापि पश्यन्तु यदा एते आदेशाः न भवन्ति चेत् सामान्येन अत्र कस्य शास्त्रस्य प्रसक्तिः अस्ति तर्हि यस्मिन् पक्षे एते न प्रवर्तिष्यते तर्हि मोनुस्वारः इत्यनेन अनुस्वारः सम्यक् खलु अस्तु तर्हि इदानीम् उदाहरणं पश्यामः अस्य एतत् इदानीं त्यजन्तु एवमेव भगिनि आं वदन्तु महोदय एतद् मकार परे हकारः भवेत् तदनन्तरं यकारः भवेत् इति खलु आम् एवम् अस्ति मकारस्य स्थाने आदेशः करणीयः किन्तु हकारे परे करणीयः हे इति पदम् आगच्छति किन्तु हे इति स्वतन्त्रं न तिष्ठति अपि तु यवल परे हे इति यवल परे इत्यनेन सह इत्यस्य सम्बन्धः भवति अतः स्वतन्त्ररूपेण हकारे परे न भवति अपि तु यकार परक हकारः अस्ति चेदेव भविष्यति इत्युक्ते तद् पूर्वम् इति पदं किमर्थम् उपयोगं न कृतम् किमिति अत्रापि मकारस्य परे अनन्तरं यवलानां पूर्वम् इति किमर्थं न उक्तम् किमिति अहं न अवगच्छामि स्पष्टं न आयाति ध्वनिः मकारस्य परे हकारः भवेत् अनन्तरं यवलानां पूर्वं हकारः भवेत् इति किमर्थं न उक्तम् इत्युक्ते तथा वदन्ति चेत् को लाभः तदा स्पष्टं भवति खलु यवल परे इत्युक्ते अस्माकं चिन्तनं सर्वदा अनन्तरम् इत्येव भवति पूर्वम् इति भवति अतः तद् यवलानां पूर्वे इति भवति चेत् उत्तमम् आसीत् खलु इति मम प्रश्नः अत्र पश्यन्तु तर्हि यदा एवं कुर्मः तर्हि अस्माकं पदद्वयम् अत्र दातव्यं भविष्यति यकारात् पूर्वं हकारः भवेत् तद् द्योतयितुम् एकं पदं पुनः हकारः मकारानन्तरं भवेत् इति द्योतयितुं द्वितीयं पदं यदा एते वदन्ति यवल परे हे तर्हि एकेनैव हे इति पदेन उभयत्र कार्यं चलति सम्यक् खलु अतः लघुरीत्या वक्तुं यवल परे हे परे एवम् उक्तं भावः तु सः एव अस्ति अस्तु किन्तु लघुशब्दैः वक्तव्यम् अल्पशब्दैः वक्तव्यं शास्त्रस्य एषा एव तु शैली अस्ति अल्पशब्दैः अधिकं वदन्ति एते अतः अल्पशब्दैः एतद् ज्ञापयितुं यत् हकारः मकारानन्तरमपि भवेत्
पुनः लकारः अपि तस्मात् परे य वाला तस्मात् हकारात् परे भवेयुः। एतद् ज्ञापयितुं यवल परे हे इति पदद्वये नैव अत्र कार्यं चलितम्। उभयविधम् अपि अर्थः अर्थलाभः अत्र जातः। अस्तु अग्रे चलामः तर्हि। अस्माकम् उदाहरणम् अस्ति, अत्र अस्माकम् उदाहरणम् अस्ति किं यः, किं यः, किं यः। अस्तु एतत् स्मर्यते खलु, एतत् मार्जयामि इदानीम्। आम् तर्हि उदाहरणम् अस्ति किम्, पुनः यः अस्ति, अकारः अस्ति, तदनन्तरं यकारः पूर्णः, यः एवमपि लेखितुं शक्यः, यः एवं मेलयित्वा अपि लेखितुं शक्यः। तर्हि अत्र पश्यन्तु, अत्र हकारः परे अस्ति, किन्तु कीदृशः हकारः अस्ति अत्र? यपरहकारः, यपरः हकारः अस्ति, यतोहि अत्र यकारः अस्ति अनन्तरं, ततः परे अकारादिकम्। अस्तु तर्हि यपरः हकारः अस्ति, पुनः अत्र मकारः अस्ति, तर्हि अस्य मकारस्य स्थाने कः आदेशः भविष्यति? अनुनासिक य, य इति। अस्तु केन वार्तिकेन? अतः एकस्मिन् पक्षे य इति आदेशः भवति, एकस्मिन् पक्षे य इति आदेशः न भवति। अतः यस्मिन् पक्षे य इति आदेशः, तदानीं किं रूपम्? एतत् उच्चारणे क्लिष्टं भवति, अतः प्रायशः अस्य प्रयोगः न क्रियते। अस्माभिः न दृश्यते खलु, लौकिकभाषायाम् अस्य प्रयोगः न दृश्यते, यतोहि उच्चारणे कश्चन क्लेशः अस्ति, अतः जनैः न प्रयुज्यते अयं। किन्तु एतत् अयं शास्त्रीयविधानम् अस्ति इदम्। अतः कियः इति एकं रूपं भवति, पुनः यस्मिन् पक्षे अयं विकल्पः जातः, इत्युक्ते विकल्पेन करोति खलु, यवल परे यवला वा, इत्युक्ते विकल्पेन यवल आदेशाः भवन्ति मकारस्य स्थाने। तर्हि यस्मिन् पक्षे अयम् अनुनासिकादेशः न भवति चेत् मूनुस्वारः इत्यस्य प्रवृत्तिः भवति सामान्येन। तर्हि मकारस्य स्थाने कः आदेशः? अनुस्वारः, अनुस्वारादेशः। अतः किं, पुनः यः इति रूपं निष्पद्यते। सम्यक् खलु? एतद् एव अस्माकम् अत्र प्रथमम् उदाहरणम् अत्र दर्शयन्ति, यवलपदे यवला वा इति वार्तिकानन्तरं प्रथमम् उदाहरणं दत्तं, किञ यः, पुनः किं यः। अस्तु एतद् रूपद्वयं तथैव। महोदय आं वदन्तु, एतस्य अर्थः अस्ति कल् क्या, यः मतलब जो पास्ट करना, कल क्या, यः किम् इत्यस्य अर्थः इति पृच्छामः खलु, यः किम्, केनचित् उक्तं यः भविष्यति, अस्माभिः न श्रुतं, किन्तु वयं पृच्छामः यः किमुक्तं भवता, तर्हि किं यः इत्येवं प्रकारेण अत्र दर्शितम् अस्ति। अस्तु आम्, अन्यः प्रश्नः अस्ति? किञ्चित् समस्या, श्वः यः पर्यः, तर्हि यः अद्य या जो प्रेजेण्ट् या पास्ट् अस्ति, एतत् ह्यः प्रेजेण्ट् नास्ति, अद्य तु प्रेजेण्ट् अस्ति, यः इत्युक्ते पास्ट् वर्तते, पुनः श्वः अस्ति फ्यूचर् अस्ति। आम्, ह्यः इत्युक्ते व्यतीतः, यः अतीतः। अस्तु तर्हि ह्यः इति, किं यः इति रूपम् अस्ति। पुनः द्वितीयम् उदाहरणं यच्छन्ति, किम् इति पदेन सह पुनः अस्ति ह्वलयति, ह्वलयति, ह्वलयति इति रूपम् अस्ति, ह्वलयति, ह्वलयति इत्यस्य अर्थः, ह्वलयति इत्युक्ते व्ययसञ्चलने अस्ति प्रायः धातुः अत्र, अतः ह्वलयति इत्युक्ते दोलयति एवम् अस्य अर्थः अस्माभिः वक्तुं शक्यः। तर्हि अत्र कीदृशः हकारः अस्ति वदन्तु, अत्र हकारः परे अस्ति मकारानन्तरं, किन्तु कीदृशः हकारः अस्ति?
हकारे परे मकारस्य स्थाने कः आदेशः भविष्यति आदेशः भविष्यति किन्तु विकल्पेन आदेशः भवति अतः एकस्मिन् पक्षे न भविष्यति यस्मिन् पक्षे न भविष्यति चेत् अनुस्वारादेशः इति अस्माभिः दृष्टमेव अतः अत्रापि रूपद्वयं यदा व आदेशः चेत् क्यों वलयति अस्तु वलयति पुनः यदा अनुस्वारादेशः चेत् किम् इति सामान्येन किं मलयति एतद्वयम् अनन्तरं वलयति स्पष्टं खलु अतः किं वलयति वलयति इति पुनः न लिखितवती अवगच्छन्ति खलु किं वलयति इति एकं रूपं पुनः क्यों वलयति इति एकं सम्यक् खलु एतद् अस्माकं द्वितीयम् उदाहरणं दत्तम् एते एकैकशः य व ल परे इति उक्तं खलु अतः पूर्वं य परक हकारस्य उदाहरणं दत्तं पुनः व परक हकारस्य उदाहरणं दत्तम् इदानीं लकार परे हकारः यदा अस्ति चेत् किं भवति एतस्य उदाहरणं किमिति व्ययसञ्चलने स्यात् एवं कन्फर्म् कुर्वन्तु किन्तु व्ययसञ्चलने इति स्यात् यतो हि वलयति इति चालयति इत्यर्थः दोलयति इत्यर्थः अत्र दत्ता वर्तते अतः व्ययसञ्चलने इति धातुः भवेत् किन्तु अन्या अस्ति चेत् भवतः एकवारं पश्यन्तु एतत् अस्तु प्रायः अयमेव धातुः अस्ति वलयति इति अस्तु पुनः अत्र उदाहरणं दत्तं किं पुनः लादयति लादयति इति लादयति किं लादयति अत्र ह्लाद इत्युक्ते ह्लाद धातुः प्रसन्नता अर्थे भवति ह्लादयति इत्युक्ते प्रसन्नं करोति इत्युक्ते आनन्दं यच्छति अस्तु अत्र कीदृशः हकारः अस्ति पुनः वयं पश्यामः चेत् तदनन्तरं पुनः आकारः एतत् सर्वं तु जानन्ति एव अतः ल परः हकारः अस्ति तर्हि मकारानन्तरं ल परः हकारः अस्ति चेत् मकारस्य स्थाने इदानीं कः आदेशः भविष्यति सम्यक् खलु यस्मिन् पक्षे न भवति चेत् कः आदेशः आदेशः कथं भवति वार्तिकेन वार्तिकेन परे यवलाभा अनेन वार्तिकेन वैकल्पिकं कथं दीयते यस्मिन् पक्षे न इति आदेशः चेत् किं लादयति एवं किञ्चित् रूपं भवति अस्तु अत्र एतद् केवलं अवधेयं यत् मकारस्य स्थाने सम्पूर्णस्य स्थाने अयम् आदेशः जायमानः वर्तते यः कश्चन अपि आदेशः पुनः अत्र किम् इति सामान्येन यदा अनुस्वारादेशः अतः किं लादयति पुनः किं लादयति एवं प्रकारेण अत्र अस्माभिः प्रयोगः कर्तुं शक्यते एतत् प्रायः दक्षिणभारते एतस्य प्रयोगः अस्माभिः क्वचित् क्वचित् दृश्यते किन्तु उत्तरभारते तु प्रायशः प्रयोगः न दृश्यते अस्तु एतत् शास्त्रीयं विधानं किन्तु अस्माभिः एवमपि लेखितुं शक्यः एवमपि लेखितुं शक्यः उभयविधमपि युक्तं किन्तु ज्ञात्वा लिखामः ज्ञात्वा प्रयोगं कुर्मः चेत् तस्मिन् धर्मः अस्ति नो चेत् अदृष्टलाभः न भवति अस्तु एवं प्रकारेण हेमपरे वा इति सूत्रे एकं वार्तिकम् आगतं हेमपरे वा इत्यस्य अर्थं वदन्ति वा एकवारम् हेमपरे वा इति सूत्रस्य विकल्पेन वा इति पदमपि अस्ति खलु अतः विकल्पेन भवति पुनः यवलपरे यवला वा इति किं वदति यवलपरे हकारपरे मकारस्य स्थाने यवला आदेशः विकल्पेन भवन्ति
आम बहु उत्तमम् तर्हि अयम् अर्थः भवति पुनः अत्र यवलपरे हकारे एतत् निमित्तेन सह आदेशानां यथा संख्यं क्रियते चेत् यकार परे हकारे परे य एव आदेशः पुनः वकार परे हकारे परे व एव आदेशः पुनः लकार परे हकारे परे ल इत्येव आदेशः भवति स्पष्टं खलु इदानीम् अग्रे चलामः अस्माकं सूत्रम् अस्ति अग्रिमम् न परे नह न परे नह इति सूत्रम् अस्ति न परे नह अत्रापि यथा म परे आसीत् यवल परे आसीत् तथा न परे अत्र पदं दृश्यते अत्र सूत्रे पदद्वयम् एव वर्तते अस्तु न परे इति एकं पदं नह इति द्वितीयं पदम् अस्ति नह इति उच्चारणार्थ अकार घटितस्य नकारस्य रूपम् अत्र न अस्ति पुनः अ अस्ति अयम् अकारः उच्चारणार्थः वर्तते इति वदन्ति तर्हि अयं नह इति प्रथमा एकवचनान्तं रूपम् अस्ति अतः अत्र नकारः आदेशः भवति कः आदेशः भवति अस्तु नकारं लिखामः अथवा न इति लिखामः चेत् सामान्य न इति आदेशः भवति पुनः न परे इति पदम् अस्ति अत्रापि हे म परे वा इत्यतः हे इति पदम् आगच्छति सप्तम्यन्तं पदम् अस्ति पुनः मोनुस्वारः इत्यतः मह इति पदम् आगच्छति षष्ट्येकवचनान्तम् अतः इदानीम् अत्रापि पश्यन्तु अत्रापि हे इत्यस्य सम्बन्धः न परे इत्यनेन सह भवति अस्तु न परे हे अतः किम् आगच्छति न परे हे अत्रापि न परे इति समस्तं पदं भवति अस्य विग्रहं वक्तुं शक्नुवन्ति आम् वदन्तु दादाजी न परः यस्मात् तस्मिन् न परः यस्मात् स न परः तस्मिन् न परे अस्तु तस्मिन् न परे हे इत्युक्ते हकारे परे अर्थात् न परे हे इत्यनेन किम् आगच्छति हकारः परे भवेत् किन्तु कीदृशः न परकारः परे भवेत् अस्तु एवं प्रकारेण हेम परे वा यवल परे यवला वा एतत् उभयत्र सर्वत्र अपि हे इत्यस्य सम्बन्धः अस्माभिः दृश्यत एव अतः न परे हे परे पुनः म इति अस्ति एव अतः मकारस्य स्थाने आदेशः इति स्पष्टं खलु मकारस्य स्थाने पुनः आदेशबोधकं पदं किम् अस्ति अत्र वदन्तु नः नः इति पदम् आदेशबोधकम् अतः मकारस्य स्थाने आदेशः करणीयः नकारः आदेशः करणीयः किन्तु कदा भविष्यति तत् स आदेशः यदा न परे हे परे इत्युक्ते न परे हे परे स आदेशः भविष्यति इत्युक्ते यदा हकारः न परे अस्ति इत्युक्ते न परः हकारः अस्ति चेत् मकारस्य स्थाने कः आदेशः भवति नकारः नकारादेशः किन्तु अत्र अत्र पश्यामः वा इति पदम् अपि अस्ति अत्र हेम परे वा इत्यतः वा इति पदम् अपि सम्बध्यते आम् हेम परे वा इत्यतः हे इति पदम् आगतं वा इति पदम् अपि आयाति अतः एतद् अपि सूत्रं विकल्पे नैव कार्यं करोति एवं प्रकारेण न परे नः हे वा पुनः मह इत्येवं पञ्चपदानि सन्ति एतेषाम् आधारेण अस्माभिः अर्थः क्रियते चेत् न परे इत्यस्य हे इत्यनेन सह सम्बन्धः मह इति षष्ठी विभक्तिः अस्ति अतः स्थाने इत्यस्य सम्बन्धः पुनः न इति प्रथमान्तम् अस्ति चेत् नकारः आदेशः अतः मकारस्य स्थाने हे न परे हकारे परे नकारादेश इति अस्य अर्थः आयाति
अत्र परिस्थितिं पश्यामः पश्यन्तु न परे हे परे अस्ति अतः अत्र न परे अपेक्षितः तस्मात् अकारानन्तरं पुनः मकारः भवेत् अत्र मकारस्य स्थाने एव आदेशः करणीयः अतः मकारः भवेत् ततः परं ह पर न परत हकारः अस्ति चेत् अस्य मकारस्य स्थाने कः आदेशः भवति नकारादेशः नकारः अस्तु किन्तु अयमपि आदेशः विकल्पेन भवति एकस्मिन् पक्षे नकारादेशः भवति एकस्मिन् पक्षे नकारादेशः न भवति अतः यस्मिन् पक्षे नकारादेशः न भवति चेत् सामान्येन यत् शास्त्रं पूर्वं प्रवृत्तं किं शास्त्रं प्रवर्तते अतः एकस्मिन् पक्षे यदा नकारादेशः न भवति चेत् अनुस्वारादेशः भवति अस्य उदाहरणं पश्यामः किमस्ति पदानाम् अनुवृत्तिः यदा सम्यक्तया ज्ञायते खलु अर्थ तर्हि अर्थः अस्माकं सुस्पष्टः भवति नो चेत् तत्र संशयः जायते अतः अनुवृत्तिः सर्वदा द्रष्टव्या एव पुनः न परे न इत्यस्य उदाहरणं यच्छन्ति किं नुते दत्तं किं नुते दत्तम् अत्र किम् अस्ति पुनः नुते अस्ति नुते नुते इत्यत्र हकारः अस्ति नकारः अस्ति पुनः कः वर्णः अस्ति वदन्तु नुते उकारः अस्ति ततः परं तकारः पुनः एकारः अस्तु तर्हि अत्रापि नकार परे हकारः अस्ति न परः हकारः अस्ति खलु अत्रापि अतः न परः हकारः अस्ति चेत् मकारस्य स्थाने कः आदेशः भविष्यति नकारादेशः भविष्यति केन सूत्रेण न परे न इति सूत्रेण अत्र नकारादेशः भविष्यति चेत् किं रूपं किं नुते किं पुनः नुते यस्मिन् पक्षे नकारादेशः न भवति चेत् तस्मिन् पक्षे किं भविष्यति किं नुते भवति पुनः किं नुते भवति महोदय एतस्य पदस्य अर्थः किम् अस्ति आं वदामि क्षणम् नु धातु गोपनार्थे अस्ति तस्य मूलधातुः अस्माभिः द्रष्टव्यः किन्तु गोपनार्थे हुते इत्युक्ते गोपयति किं हुते किं गोपयति इत्यर्थः भवति तस्य सम्यक् खलु आमां सम्यक् अस्तु तर्हि एवं प्रकारेण अत्र रूपद्वयं जातम् अस्तु किं हुते इत्यपि रूपं जातं पुनः किं हुते इत्यपि रूपं जातं केन शास्त्रबलेन न परे न इति शास्त्रेण आम् अत्र विकल्पेन कः आदेशः कृतः नकारादेशः विकल्पेन यस्मिन् पक्षे नकारादेशः नास्ति चेत् अनुस्वारादेशः अतः किं हुते इति इदानीं ग्रन्थं पश्यामः किञ्चित् अत्र लिखन्ति न परे नः इति सूत्रं लिखितं पुनः लिखन्ति न परे हकारे मस्य नो वा इत्युक्ते मकारस्य स्थाने अत्र पश्यन्तु स्थाने इत्यस्य उल्लेखः नास्ति आदेशपदस्य उल्लेखः नास्ति किन्तु अस्माभिः अवगन्तव्यं षष्ठ्यन्तम् अस्ति चेत् स्थाने अस्ति प्रथमान्तम् अस्ति चेत् आदेशः अस्ति पुनः न परे हकारे इत्यस्य अर्थः अस्माभिः दृष्टः एव अतः न परे हकारे परे मकारस्य स्थाने नकारादेशः विकल्पेन भवति अतः किं नुते इत्यपि रूपं किं नुते इत्यपि रूपं किन्तु अत्र मूलपदं किं पुनः नुते इति मूलरूपम् अत्र न दत्तं केवलम् उदाहरणद्वयं दर्शयन्ति वैकल्पिकं रूपद्वयं दर्शयन्ति
इतः परम इत्युक्ते एतत् सूत्राणां काचित् इत्युक्ते भेदः अत्र दृश्यते बहुत्र पुस्तकेषु क्वचित् इदानीम् एव आद्यन्तौ टकितौ इति दत्तं क्वचित् च ङोः कुक्तुक्षरि पुनः एतत् डहसि धुट् क्वचित् पूर्वम् अस्ति क्वचित् ङोः कुक्तुक्षरि पूर्वम् अस्ति अतः भवतां पार्श्वे यत् पुस्तकम् अस्ति तत् तत्र किं सूत्रम् इदानीम् आगच्छति वदन्तु आम् अर्चना जी भवत्याः पार्श्वे यत् पुस्तकम् अस्ति तत्र किं अस्ति खलु एषः भेदः दृश्यते अत्र आद्यन्तौ टकितौ इति सूत्रं क्वचित् दत्तम् अस्ति क्वचित् डहसि धुट् इति अस्ति किन्तु पूर्वं डहसि धुट् इति पश्यामः चेत् अधिकम् उपयुक्तं भवति इति मे मति यतोहि आद्यन्तौ टकितौ किम् अस्ति मम पुस्तके अपि आद्यन्तौ टकितौ इत्येव पूर्वं किन्तु एतत् परिभाषाशास्त्रं भवति आद्यन्तौ टकितौ इति आदेशस्य स्थाननिश्चायकं तर्हि आदेशः कः अस्ति इति अस्माभिः पूर्वं ज्ञेयः खलु अतः डहसि धुट् इति सूत्रं वयं पूर्वं चर्चयामः ततः परम् आद्यन्तौ टकितौ इति चर्चयिष्यते अद्य समयः जातः खलु चर्चयितुं शक्नुमः समयः जातः समाप्तः अस्तु तर्हि श्वः चर्चयिष्यामः चिन्ता नास्ति श्वः पूर्वं वयं डहसि धुट् इति चर्चयिष्यामः पुनः आद्यन्तौ टकितौ इति द्रक्ष्यामः यतोहि आदेशज्ञानानन्तरम् एव कस्य तत्र सूत्रस्य आवश्यकता अस्ति इति अनन्तरम् एव ज्ञेयं चेत् एवं रीत्या अस्माभिः द्रक्ष्यते अस्तु तर्हि हरि ओम् महोदय एका जिज्ञासा अस्ति हरि ओम्